हाँ। अथ अमरकोशः नामलिङ्गानुशासनं प्रथमं काण्डं नरकवर्गः स्यान्नारकस्तु नरको निलयोर्गतिस्त्रियां तद्भेदादपनावीचि महारौरवरौरवाः सङ्घातः कालसूत्रं च इत्याद्या सत्त्वास्तु नारकाः प्रेता वैतारिणी सिन्धुः हाँ। यादलक्ष्मी तत्र सङ्घातः कालसूत्रं चेत्याद्याः सत्त्वास्तु नारकाः प्रेता वैतरणी सिन्धुः। हम्म। सङ्घातः कालसूत्रं चेत्याद्या सत्त्वास्तु नारकाः प्रेता वैतरणी सिन्धुः स्यादलक्ष्मीस्तु निर्वृतिः विष्ठिराजु कारणातु यातना तीव्रवेदना पीडा बाधा व्यथा दुःखम् आणमस्यम् आमनस्यम्। अमनस्यं प्रसूतिजं स्यात् कष्टं कृत्समाभीलं विश्वेषां भैद्यगां यत् इति अमरसिंहप्रणीते नामलिङ्गानुशासने प्रथमकाण्डे नरकवर्गः पुनरेकवारं वदति वा? स्यान्नारकस्तु नरको निलयो दुर्गतिस्त्रिया तद्भेदास्तपणावीचि महारौरवरौरवाः सङ्घातः कालसूत्रं चेत्याद्या सत्त्वास्तु नारकाः प्रेता वैतरणे सिन्धुः स्यादलक्ष्मीस्तु निर्वृतिः युष्टिराजुः कारणातु यातना तीव्रवेदना पीडा बाधा व्यथा दुःखमामनस्यं प्रसूतिजं स्यात् कष्टं कृच्छ्रमाभीलं दृष्टेषां वैद्यगाम्यत् इति नरकवर्गः अस्तु। हम्म? शान्तिमन्त्रं शान्तिमन्त्रं वदति वा? सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः।